च नम उर्वर्जाय च खल्याय च नमो वन्याय च रक्षाय च नमः स्रवाय च प्रतिस्रवाय च नम आसुखेनाय च सुरथाय च नमः सूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो पर्मिणे च परूधिने च नमः श्रुताय च श्रुतसेनाय च नमो धुन्धुयाय च हनन्याय च नमो धिष्णवे च प्रमिसाय च नमो निखङ्गिणे च कुदिमते च नमस्तीक्ष्णे कवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः कात्याय च नेप्याय च नमः कुल्याय च सरस्याय च नमो नाधेयाय च वैसन्ताय च नमः कूप्याय च वक्याय च नमो विद्याय च तप्याय च नमो गहि विकृतविलोहित नमस्ते असु भगवः जाते सहस्रगुंहेतयोन्यस्मन्निव पन्तुताः सहस्राणि सहस्रसो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असङ्ख्याता सहस्राणि चेरुता अधिभूम्यां मातेकादशसहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवे तरिखे भवा अधितेकादशसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः सितिकण्ठादिवगुं रुद्रा उपसिताः तेकादशसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः सितिकण्ठाः सर्वा अधः क्षमाचराः तेकादशसहस्रयोजने वधन्वानि तन्मसि जयवृक्षे नीलग्रीवा विलोहिताः तेकादशसहस्रयोजने वधन्वानि तन्मसि जयभूतानामधिपतयो पिशिकासाः कपतिनः तेकादशसहस्रयोजने वधन्वानि तन्मसि जयपदामतिरचय ऐलविदा आयुर्युधः तेकादशसहस्रयोजने वधन्वानि तन्मसि जयतीर्थानि प्रचरन्ति शिराहस्तानि खङ्गिणः तेकादशसहस्रयोजने वधन्वानि तन्मसि जयने कुविदन्ति पात्रे कुपिबतो जनान्न तेकादशसहस्रयोजने वधन्वानि तन्मसि जयेतावन्तश भूयागुंसशदिशो रुद्राभितस्थिरे तेकादशसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो चेदिविजे काम्बरिकमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोधीचीर्दशोद्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते चन्द्रिमौजनो द्वेष्टितमेकाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो चेन्तरिक्षे जयकाम्बातरिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोधीचीर्दशोद्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते चन्द्रिमौजनो द्वेष्टितमेकाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जय पृथिव्यां जयकामन्नमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोधीचीर्दशोद्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते चन्द्रिमौजनो द्वेष्टितमेकाञ्जं मे दद्मः। हरिः ओम।